What is Avatarimika Bhashya? Avatarimika Bhashya. Avatarimika Bhashyam. Avatarimika Bhashyam nama एतत् सूत्रस्य पीठिका दीयते प्रस्तावना प्रस्तावना तत् लिङ्गनि मधुरस्य सर्वैरपि अङ्गीकृतं सर्वैः भाष्यकारैः एतत् स्वीकृत्य एव प्रवृत्तिं कुर्वन्ति उपक्रमोपसंहारवोऽभ्यासो पूर्वताफलं षट् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये इति यानि शास्त्रतात्पर्यनिर्णेतॄणि षड्विधानि लिङ्गानि स्मृतानि तान्यपि द्वैते एव विलोक्यन्ते एतदुच्यते इदानीं यदा कदापि वेदवाक्यानाम् अर्थात् उपनिषद् तत्रापि उपनिषद्वाक्यानाम् अर्थकरणे उपनिषद्वाक्यस्य यथार्थः अर्थः कः निजार्थः कः इत्यस्मिन् विषये षड्विधानि तात्पर्यलिङ्गानि आवश्यकानि भवन्ति षड्विधतात्पर्यलिङ्गैः यः अर्थः प्रतिपाद्यते स एव अर्थः प्रामाणिको भवितुम् अर्हति इति वर्तते यदि एतत् षड्लिङ्गानि पूर्ण पुस्तके उपयोग्य एवं किन्तु एकश्लोकद्वयम् अपि नैव तत्र इदानीम् अद्वैतभाष्ये पञ्चमहावाक्यानि इति उच्यन्ते तत्त्वमसि अहं ब्रह्मास्मि इत्यादि पञ्च महावाक्यानि इति ते प्रतिपादयन्ति तत्रैव विशेषरूपेण अद्वैतं निरूप्यते इति तेषाम् अभिमतम् अतः तेषां वाक्यानां कृते उपक्रमोपसंहार अभ्यासोपूर्वताफलम् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णयति इति षड्विध तात्पर्यनिर्णायकलिङ्गानि तत्र किं वदति इति सर्वैर्विचार्यते उपनिषदि अनन्तरं पुनः अस्माकं पुनः इदानीम् अत्र भेदः सुस्पष्टतया उक्तो वर्तते इति येषां वाक्यानाम् उद्धरणम् अस्माभिः क्रियते द्वासपर्णास युजासकाय इत्यादि वाक्यं तत्र उपसंहारादि तात्पर्यनिर्णायकलिङ्गैः कः अर्थः निरूप्यते इति अत्रैव पुनः विशेषरूपेण अत्रैव अत्र न लोकत्रयम् इति न एतादृश मुख्यवाक्यानां कृते यत्र यानि भेदप्रतिपादकमुख्यवाक्यानि सन्ति तत्र उपक्रमादीनां प्रयोगः अद्वैतमतेपि तैरेव उच्यते अत्र यत्र तु सर्वम् आत्मैवाभूत् तत्र केन कं पश्यति अथवा ब्रह्मविद् ब्रह्मैव भवति इति वाक्यं वर्तते ब्रह्मविद् ब्रह्मैव भवति अहं ब्रह्मास्मि तत्त्वमसि
इत्यादीनि वाक्यानि तैः प्रसिद्धतया यानि वाक्यानि उपयुज्यन्ते तत्र कः अर्थः प्रतिपादितः इत्यस्मिन् विषये एतेषां निर्णायकलिङ्गानां प्रवृत्तिः तत्र भवति। सर्वत्र वेदेषु प्रवृत्तिं न कुर्मः। यदि यदि यः कोऽपि वदेत् तर्हि तत्रापि एतद् अन्वेष्टव्यं भवति। तत्र कः उपक्रमः कः, अनन्तरम् उपसंहारः, तत्र तत्प्रकरणं स्वीकृत्य आलोचनीयम्। एकस्मिन् प्रकरणे एकं वाक्यम् आगच्छति, तत्प्रकरणे उपसंहारवाक्यं किम्, उपक्रमवाक्यं किम्, उपसंहारवाक्यं किम्, पुनः पुनः कः विचारः अभ्यासरूपेण अत्र उक्तः। एवं तत्र अर्थनिर्णयकृते कः अर्थः अत्र उपनिषदः कः अर्थः अभिमतो वर्तते इति निर्णयार्थं तदुपयुज्यते। अत एव इदानीम् एतैः किमुक्तम्, अतः द्वासुपर्णा इति इदं वाक्यं स्वीकृत्य अत्र उपक्रमसंहादेनां समन्वयः अत्र एतैः कृतः, सम्यक् कृतः। अत्र एकं भेदपरतया तदेव उच्यते, अत्र स्मृतानि तान्यपि द्वैते एव विलोक्यन्ते, द्वैतमते एव एतानि तात्पर्यनिर्णायकलिङ्गानि विलोक्यन्ते, अर्थात् द्वैते विषये एव भेदप्रतिपादने एव पञ्च एतत् तात्पर्यनिर्णायकानि लिङ्गानि वर्तन्ते इति उक्तं। कुत्र इति चेत् श्वेताश्वतर उपनिषदि द्वासुपर्णा सयुजासकाया इति वर्तते। तत्र उपक्रमः द्वासुपर्णा इत्युपक्रमः, अन्यमेषम् इति उपसंहारः, तयोरन्यः अनश्नन् इति उपपत्तिः वर्तते, अन्यमेषम् इति अभ्यासः वर्तते, ईश्वरसम्बन्धि भेदस्य शास्त्रं विना अप्राप्तेः अपूर्वता वर्तते, वीतशोकः इत्यादिरूपेण फलम् उक्तम्, अस्य महिमानम् एति इति अर्थवादोऽपि वर्तते, अन्यः अनश्नन् इति उपपत्तिश्च इति इत्येवम् अन्यत्रापि एतानि मृग्याणि इति उच्यते। पूर्वाचार्यैः एतस्मिन् विषये षड्विध तात्पर्यनिर्णायकलिङ्गानि कानि इति सम्यगेव उक्तं। यः कोऽपि अन्यद्वाक्यं गृहीत्वा, वेदवाक्यं गृहीत्वा पश्यतु अत्र अद्वैतमेव प्रतिपाद्यते इति यदि वदति तर्हि अस्माभिः पुनः तत्प्रकरणं स्वीकृत्य तत्र उपक्रमादीनां तात्पर्यनिर्णायकलिङ्गानाम् अन्वेषः करणीयः, गवेषणम् अस्माभिः करणीयम् इति एव उच्यते। ननु फलवती अज्ञाते अर्थे शास्त्रतात्पर्यात् तादृशम् अद्वैतं तस्य गोचरः, वैफल्यात् ज्ञातत्वाच्च द्वैतं न तद्गोचरः, किन्तु अनुद्यमानमेव तत् चेन्नैवं तदेव उच्यते। तैः अद्वैतिभिः एतस्मिन् विषये किं क्रियते? द्वासुवर्णासयुजासकाया समानं वृक्षं परिषस्वजाते तयोरन्यः पिप्पलं स्वाद्वत्ति अनश्नन्नन्यो अभिचाकशेति इत्यत्र स्फुटतया भेदः निरूप्यते। एवञ्च भेदः अङ्गीक्रियते वा न वा इति प्रश्नः। अतः तैरुच्यते अस्माभिरपि भेदः अङ्गीक्रियते भोः, एवञ्च भेदः अङ्गीकृतः स्यात् भवद्भिः इत्युक्ते नैव। अस्माकं मते सत्तात्रैविध्यम् अङ्गीकृतं, व्यावहारिकसत्ता, प्रातिभासिकसत्ता, पारमार्थिकी सत्ता इति सत्तात्रैविध्यं सर्वत्र अस्माभिः अङ्गीकृतं। सत्ता अस्माभिः न, तैः अद्वैतमते एव, अद्वैतमते तथा अङ्गीकृतं वर्तते। पारमार्थिकसत्ता अर्थात् पारमार्थिकसत्यत्वं केवलं ब्रह्मणि वर्तते इति तेषां वादः। अनन्तरं
व्यावहारिकसत्त्वं पुनः लोके अस्माकं सर्वत्र दृश्यते। इदानीम् अयं जीवः तस्मात् जीवात् भिन्नो वा न वा? भिन्नः एव, स्पष्टं प्रत्यक्षरूपेण ज्ञायते। एवञ्च भेदः वर्तते किल, प्रत्यक्षरूपेण ज्ञायते किल इत्युक्ते वर्तते अयं व्यावहारिकभेदः। यदा सर्वे एकीभवन्ति, यदा तत्त्वमस्यादि वाक्यश्रवणानन्तरम् उपासनानन्तरम् अनन्तरं यदा मोक्षः भवति तदानीं भेदः न तिष्ठति, तदानीम् अभेदः भवति। अतः तावत्पर्यन्तं भेदः अस्माभिरपि अङ्गीक्रियते एव। अतः परन्तु अयं भेदः अपगच्छति, ब्रह्मज्ञाने जाते अयं भेदः अपगच्छति। अतः अयं भेदः व्यावहारिकभेदः, व्यवहारकाले मात्रे विद्यमानः भेदः व्यावहारिकभेदः भवति इति कथयन्ति। अनन्तरं तत्र व्यावहारिकसत्ता कुत्र वर्तते? जगति। एतस्मिन् पुस्तके अत्र सर्वत्रापि व्यावहारिकसत्ता वर्तते। प्रातिभासिकी सत्ता कुत्र वर्तते? प्रातिभासिकी सत्ता प्रतिभासकाले यद्वस्तु अस्माकं दृश्यते तद्वस्तुनि प्रातिभासिकसत्ता अङ्गीक्रियते। इदानीं शुक्तिः भवति, समुद्रस्य समीपे शुक्तिः, काच् शुक्तिः भवति। तद्दृष्ट्वा किं जायते अस्माकं? दूरतः तत्र शुक्तिः भवति, इयं शुक्तिः, परन्तु दूरतः तद्दृष्ट्वा इदं रजतम् इति ज्ञानं जायते। इदानीं रजतं दृष्टं किल? दृष्टम्। इदानीं यतः इदं रजतम् इति ज्ञानं सञ्जातम् अस्माकम्, अतः यदि तत् समीपं गच्छामः तर्हि ओ नेदं रजतम्, इयं शुक्तिः इति बाधज्ञानं भवति। बाधज्ञानं भवति। बाधज्ञानं नाम अभावज्ञानं। इदं न रजतम् इति बाधज्ञानम् अस्माकम् अनन्तरं भवति, तत्र यदि समीपं गच्छामः तदा। एवञ्च पूर्वं ज्ञानं सञ्जातं वा न वा? सञ्जातं। प्रतिभातं वा न वा? प्रतिभातम्। एवञ्च प्रतिभासकाले अर्थात् यत् तदानीमेव दर्शनं भवति, तदानीं दृश्यते। यद्यपि तद्वस्तु नास्ति तत्र, शुक्तौ रजतं वर्तते वा? नैव, परन्तु रजतं रजतस्य अनुभवः सञ्जातः। एवञ्च रजतज्ञानं जातम्। एवञ्चेत् इदानीम् अत्र पुस्तकं वर्तते, अत्र दृष्ट्वा इदं पुस्तकमिति ज्ञानं जातं। ज्ञातं वा? ज्ञातं। परन्तु पुनः समीपं गत्वा यदि पश्यामि, दूरं गत्वा पश्यामि, अथवा श्वः एतत् पश्यामि, सर्वदा एतत् पुस्तकमेव भवति। अतः तैः उच्यते एतत् व्यावहारिकसत्ता अत्र वर्तते, व्यावहारिकसत्ता वर्तते अत्र। वेदान्तजन्यचरमवृत्तिज्ञानानन्तरम् इति उच्यते तैः अयं शब्दः। वेदान्तानाम् अध्ययनेन चरमवृत्तिज्ञानम् इति जायते, अन्तिमवृत्तिज्ञानम् अस्माकं भवति। तदानीं चरमवृत्तिज्ञानानन्तरम् एतादृशव्यावहारिकज्ञानं सर्वं नश्यति। तदानीं ब्रह्म एव एकम् अवशिष्यते, न किञ्चिदपि जगति भवति इति अद्वैतिनां वादः वर्तते। अतः अनन्तरं यत् रजतं दृष्टं, परन्तु पुस्तकज्ञानवत् रजतज्ञानं न वयं स्प्रष्टुं शक्नुमः। रजतं पुस्तकं स्पर्शितुं शक्यते, स्प्रष्टुं तत् यत् रजतम् आसीत् तस्य ग्रहणं वा अथवा स्पर्शनं वा कर्तुं न शक्यते। एवञ्च प्रतिभासमात्रकाले वर्तते, अतः दर्शनकाले एव तत्र वर्तते, अनन्तरं नास्ति। अतः रजतं किम्? एवं चेत् किं व्यावहारिकं वा उत पारिमार्थिकं वा? न, प्रातिभासिकं।
तत्र सत्ता वर्तते, यतः दृष्टं सत्ता वर्तते चेत् तत्र प्रातिभासिकी सत्ता, अत्र व्यावहारिकी सत्ता। हाँ, प्रातिभासिकी सत्ता इति उच्यते। एवमेव यत्र यत्र अस्माकं भ्रान्तिर्भवति, यत्र भ्रान्तिज्ञानम् अस्माकं जायते, तत्र सर्वत्रापि प्रातिभासिकसत्ता भवति वस्तुनि इति तेषां सिद्धान्तः। अतः अतः त्रिविधा सत्ता तैः अङ्गीकृता वर्तते। अस्माभिः पुनः एकमेव सत्ता, पारमार्थिकी सत्ता। अनन्तरं भ्रान्तिः भवति, भ्रान्तिज्ञानं भवति। तत्र का सत्ता इति नैव आलोच्यते। ज्ञानं भ्रान्तिज्ञानं, यथार्थज्ञानं भ्रान्तिज्ञानं, तावदेव। इदानीं पुस्तकं वर्तते, तैः एतत् सर्वं ज्ञातव्यं भवति। तैः किं क्रियते? अनुमानं क्रियते। किमिति अनुमानं क्रियते? विश्वं मिथ्या, किमुच्यते? विश्वं मिथ्या दृश्यत्वात् इति अनुमानं क्रियते। दृश्यत्वात् अर्थात् तैः, यतः विश्वम् एतत् सर्वं विश्वं मिथ्या भवितुम् अर्हति। कुतः? दृश्यत्वात्, दृश्यते अस्माकं। अतः वस्तुनि सर्वत्रापि दृश्यत्वं वर्तते। अत्र इदानीम् इदं दृष्टं मया, अत्र किं वर्तते? दृश्यत्वं, दर्शनविषयत्वम् अत्र वर्तते, दर्शनकर्मत्वम् अत्र वर्तते। एवञ्च दृश्यत्वं यत्र यत्र भवति तत्र तत्र मिथ्यात्वम् इति व्याप्तिः। तत्र दृश्यत्वं यत्र यत्र भवति अत्र दृश्यत्वं भवति। अतः इदमपि वस्तु मिथ्या। किं दृष्टान्तः कः? यथा रजतम् इत्येव दृष्टान्तः। तत्र दृश्यत्वं वर्तते वा न वा? वर्तते। किं तद्वस्तु ग्रहीतुं शक्यते वा? हा, मिथ्या किल? सर्वैरपि मिथ्या इति अङ्गीकृतं रजतम्। अतः यत्र दृश्यत्वं वर्तते तत्र मिथ्यात्वं वर्तते। दृष्टान्तः कः? रजतम्। अतः यत्र यत्र दृश्यत्वं तत्र मिथ्यात्वं वर्तते इति तैः उच्यते। परन्तु अस्माभिः उच्यते एकस्मिन् प्रदेशे यत्र भ्रान्तिः भवति तत्रैव वस्तु न उपलभ्यते। तत्र दृश्यत्वं वर्तते, मिथ्यात्वमपि वर्तते। भवतु नाम अत्र पश्यतु, सर्वत्र यानि वस्तूनि अस्माकं परितः सह विलसन्ति तेषां वस्तूनां अभिनव तेषां वस्तूनां यदा अस्माकं ज्ञानं जायते तदानीं तत्र गत्वा यदि स्पर्शनं कुर्मः न गच्छति। द्रष्टुं शक्यते, पठितुं शक्यते, उपलभ्यते, स्प्रष्टुं शक्यते। अतः अस्माभिरपि तदेव अनुमानं क्रियते, विश्वं सत्यं। कुतः? दृश्यत्वात्। विश्वं सत्यं दृश्यत्वात्। ನೀರು किञ्चित् जलम् अत्र निक्षिपतु। No, not that one, another one. अस्य स्पर्शनं पुनः. Железные кружки, тогда он не будет касаться, тогда не нужно будет очищать. Сейчас нужно очистить. Эти кружки, они не цивилизованные. Потому что из них нельзя, не касаясь. No, another.
नैव एतत् पुस्तकस्य स्पर्शनं करणीयम्। यस्। अतः अस्माभिः अपि तथैव अनुमानं क्रियते। विश्वं सत्यं कुतः? दृश्यत्वात्। पुस्तके दृश्यत्वं वर्तते। अत्र अत्र अस्य किमुच्यते? न अस्य अस्य किं नैव एतद्वस्तु न। एतद्वस्तु एतद्वर्तते किं किल किमपि उच्यते। इदानीं श्रुतिपदं न आगच्छति। उपबर्हणम्। भागवते उक्तम्। द्वितीयस्कन्धे सत्यां क्षितौ किं किशुपुः कशुपुः प्रयासैः बाहोपसिद्धे ह्युपबर्हणैक्यम् सत्यञ्जलौ किं पुरुपर्णपात्रैः दिग्वस्त्रलाभे कति सति किं दुकूलैः इति उच्यते। अतः एवं बाहूपसिद्धे ह्युपबर्हणैक्यम् उपबर्हणं कुतः आवश्यकम् इति उच्यते। अतः एतदुपलभ्यते इदम्। एवञ्च यत्र यत्र दृश्यत्वं भवति तत्र तत्र सत्यत्वं दृश्यते भोः। यथा नास्माभिः एकमेव वस्तु प्रदर्श्यते। यथा रजतम् इति एकमेव प्रदर्शयन्ति अद्वैतिनः। अस्माभिः किं क्रियते? यथा पुस्तकम् उपदेशः सर्वाण्यपि वस्तूनि पश्यतु भोः, तत्र एकस्मिन् प्रदेशे यदि दृश्यत्वं वर्तते मिथ्यात्वमपि यदि भवति तर्हि तद् भ्रान्तिज्ञानं भवति। तत्स्वीकृत्य सर्वत्रापि तथा व्यवहारं कः करोति? एकं मनुष्यं पश्यतु। एवम् एवम् एकं मनुष्यं पश्यतु इदानीं। अयं रोगग्रस्तः मनुष्यत्वात् इति वक्तुं शक्यते वा? कुत्र वर्तते? रोगिणम् एकम् आनीय अत्र पश्यतु, अयं रोगी, मनुष्यत्वम् अत्र वर्तते किल? अतः यत्र यत्र मनुष्यत्वं तत्र तत्र रोगवत्वं सर्वे रोगिणः इति वक्तुं शक्यते वा? विशेषः सः रोगी भवितुम् अर्हति। मनुष्यत्वं वर्तते, परन्तु मनुष्यत्वरूपहेतुना सर्वत्रापि रोगी इति कथं वा साधयितुं शक्यते? एवमेव सर्वत्र जनाः सन्ति निरोगाः, तद्दृष्ट्वा वक्तव्यम्। अतः सर्वेष्वपि वस्तुषु सत्यत्वं दृश्यत्वं वर्तते, सत्यत्वं वर्तते। अतः इदं विश्वं सत् इति अस्माभिः साध्यते। एवञ्च तैः किं क्रियते? प्रातिभासिकी सत्ता, व्यावहारिकी सत्ता, पारमार्थिकी सत्ता इति सत्तात्रैविध्यम् अङ्गीकृतम्। एवञ्च सत्तात्रैविध्यं वर्तते। अतः ते किं वदन्ति? व्यावहारिकभेदः अत्र वर्तते। जगति सर्वत्रापि व्यावहारिकभेदः वर्तते। एतत् सर्वं मिथ्या इत्येव उच्यते। अतः द्वासुपर्णा सकाया समानं वृक्षं परिशस्व जाते इत्यत्र यः भेदः उपनिषदि एव यः भेदः उक्तः, सः भेदः लोके विद्यमानं व्यावहारिकभेदं स्वीकृत्य अनुवादः कृतः। कुतः अनुवादः कृतः? एतत् मिथ्या असत्यम् इति वक्तुं तत्र श्रुतौ एव अनुवादः कृतः। अनन्तरं तत्त्वमसि इत्युक्त्वा सर्वत्र अभेद एव वर्तते, भेदः नास्ति इति खण्ड्यते। इदानीं पश्यतु, ज्ञातं वा किमुक्तमिति?
हा तत्र किं नाम इदानीं भवद्भिः एकः विषयः उच्यते, सः विषयः समीचीनः न भवति, तदानीम् अहं किं करोमि? एवमेव खण्डनं न वक्तव्यं। प्रथमतः किं करणीयं? भवद्भिः यः विषयः उक्तः सः विषयः अनुवादनीयः। प्रथमं स तु विषयः अनूद्यः भवेत्। अहं सर्वं भवद्भिः यदुक्तं तत्सर्वम् अनुवदामि प्रथमतः। एतत् किल भवद्भिः उक्तं, इदानीं खण्ड्यते इति अनन्तरं खण्डनं क्रियते। तत्पूर्वं किमुच्यते? अनुवादः क्रियते। अनुवादः एवमेव ते वदन्ति तत्त्वमसि इत्यादि वाक्येन अभेदं बोधयितुं दासुपर्णा इत्यादीनि यानि वेदवाक्यानि वर्तन्ते तानि वाक्यानि भेदम् अनुवदन्ति। कुतः अनुवदन्ति? खण्डनार्थम्। इदानीं भवद्भिः यः विषयः उच्यते, इदानीम् अत्र उपबर्हणम् अस्ति, एतद् उपबर्हणं नीलवर्णम् अस्ति इति भवद्भिरुच्यते। अनन्तरम् अहं वदामि, भोः एतद् नीलवर्णं न श्वेतवर्णयुक्तं वर्तते इति अहं खण्डनं करोमि। पूर्वं किं करोमि अहं? भवताम् अभिप्रायः कः? इदम् उपबर्हणं नीलवर्णयुक्तम् इति किल भवद्भिः उक्तम् इति प्रथमतः अनूद्य तन्न, यतः भवतां दृष्टिदोषः अत्र वर्तते, अत्र श्वेतवर्णयुक्तत्वं वर्तते, इदं वस्तु श्वेतवर्णम् अस्ति, यतः अन्यानपि आह्वयतु, सर्वे एतद् दृष्ट्वा किं वदन्ति इति परीक्षां करोतु, सर्वैरपि उच्यते एतत् श्वेतवर्णम् इत्येव उच्यते, अतः भवत्सु दृष्टिदोषः वर्तते, अतः नीलवर्णः इति उक्तम्, अतः नीलवर्णो नास्ति इति खण्ड्यते। खण्डनात् पूर्वं किं क्रियते? भवताम् अभिप्रायः कः उक्तं, मया पुनः तस्य अनुवादः करणीयः खण्डनात् पूर्वम्। अथवा किं भवति? एवमेव साक्षात् यदि खण्डनं क्रियते, तथा मया न उक्तं भोः, तथा मया न उक्तं, मया अन्यदेव उक्तम् इति यदि भवान् वदेत्, तथा न वक्तव्यम् इति दृष्ट्या भवतां यः विषयः वर्तते तं विषयं यः खण्डनकर्ता वर्तते सः तं विषयं स्वीकृत्य प्रथमतः पूर्णरूपेण स तु विषयः अनूद्यः भवेत्, तस्य विषयस्य अनुवादः भवेत्, तदानीं निर्णायकः वर्तते। सः एवमेव उक्तवान् किल, आम् इति सः वदति, भवान् एवमेव उक्तवान् किल, आम् इति सः अङ्गीकरोति, अनन्तरं खण्डनं क्रियते। यदि एवं न भवति, नैव तथैव इदानीम् अद्वैतिनः वदन्ति श्रुतिषु बहूनि वाक्यानि सन्ति, तत्त्वमसि इति वाक्येन सिद्धान्तवाक्यं तत्, अन्यत् सर्वं पूर्वपक्षवाक्यम्, अर्थात् भेदः अनुद्यते, एवं जगति भेदः वर्तते इति वदन्ति, तन्न तत्त्वमसि अहं ब्रह्मास्मि सर्वं खलु इदं ब्रह्म इति उत्तरत्र खण्डनार्थं श्रुतिः एव प्रथमतः भेदम् अनुवदति इति वदन्ति। तथा वदन्ति, अतः अत्र उच्यते नैव नेदं वाक्यम् अनुवादवाक्यम्, इदं वाक्यं न अनुवादवाक्यं, किन्तु साक्षात् विषयमेव वदति, प्रमुख प्रधान विषयमेव इदं वाक्यं वदति इति वक्तुम् उपक्रमो संहार अभ्यासः पूर्वताफलम् इत्यादीनि अस्माभिः प्रदर्शितानि सन्ति।
Анувада в данном случае толкование. ननु फलवती फलवती अज्ञाते अर्थे तद् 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 सम्यक् मुख्य ननु फलवती अज्ञाते अर्थे फलवती शास्त्रतात्पर्यात् तादृशम् अद्वैतं तस्य गोचरः वैफल्यात् ज्ञातत्वाच्च द्वैतं न तद्गोचरः किन्तु अनूद्यमानमेव तद् इति चेन्मैवं तदेव उच्यते तद् अनूद्यमानमेव वर्तते तत्र लिखितं किल अवतरणिका भाष्यं सप्तमवाक्यं ननु फलवती अज्ञाते अर्थे शास्त्रतात्पर्यात् षष्ठमवाक्यं द्वैतं न तद्गोचरः उपलब्धं वा नोपलब्धं वा किं भोः अत्र अत्र समीचीनं ननु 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 अज्ञाते अर्थे फलवती शास्त्रतात्पर्यात् अतः तैः उच्यते नैव शास्त्रस्य अद्वैते एव तात्पर्यं वर्तते द्वासुपर्णासयुजासकाय इति वाक्यं यदि वेदम् अनुवदति वेदं वदेत् तर्हि लोके अस्माकं भेदः सिद्धो वर्तते ज्ञातं किल आवयोर्मध्ये भेदः वर्तते अनयोर्वस्तुनोर्मध्ये भेदः वर्तते एतद्वस्तुनः सकाशात् मम भेदः ज्ञातः वर्तते एवञ्च भेदस्य सर्वत्र ज्ञातत्वात् शास्त्रस्य आवश्यकता कुतो वर्तते शास्त्रे कुतः भेदः प्रतिपादनीयः लोके एव अस्माकं सिद्धमस्ति अतः शास्त्रं किं प्रतिपाद्यते अज्ञातार्थमेव शास्त्रं प्रतिपाद्यते अतः अद्वैतं पुनः अज्ञातमस्ति अतः शास्त्रस्य तत्रैव तात्पर्यं वर्तते अतः अज्ञातार्थज्ञापकः विधिः इति उच्यते मीमांसाशास्त्रे अज्ञातार्थज्ञापको वेदभागः विधिः इति वर्तते विधिवाक्यं नाम तथैव अज्ञातार्थज्ञापकत्वम् एवञ्च एवञ्च यदि अद्वैते शास्त्रस्य तात्पर्यं वर्तते इति यदि अङ्गीक्रियते तर्हि समीचीनं भवति यतः अद्वैतस्य अज्ञातत्वात् इदानीं कस्यापि आवयोर्मध्ये ऐक्यं वर्तते इति कथं वदति अतः शास्त्रम् आवश्यकं भवति अतः शास्त्रस्य अद्वैते तात्पर्यं वर्तते यदि द्वैतवाक्यं भवति शास्त्रे द्वासुपर्णा इत्यादि वाक्यं भवति तर्हि तद् अनुवादवाक्यं अनुवादवाक्यं तत् उत्तरत्र अद्वैतं प्रतिपादयितुम् अनुवादं करोति इति वक्तव्यम् इति अनुवादवाक्यम् एवम् अनुवादवाक्यमेव भवति तत् अनुद्यमानत्वात् उत्तरत्र खण्डनार्थम् अनुद्यमानत्वात् अनुवादवाक्यम् इत्येव भवति अतः तदेव उच्यते अज्ञातेऽर्थे फलवति शास्त्रं तात्पर्यात् तादृशमद्वैतं तस्य गोचरः वैफल्यात् ज्ञातत्वाच्च द्वैतं न तद्गोचरः द्वैतं पुनः शास्त्रगोचरः न कुतः ज्ञातत्वात्
फलमपि नास्ति। ज्ञातं वा? अतः नैव तत्र कारणद्वयम्। एकं पुनः द्वैतं ज्ञातं वर्तते लोके इदानीम्। अनन्तरं द्वैतं फलं भवितुं नार्हति शास्त्रस्य। यत् अज्ञातं वर्तते तदेव फलं भवति। यदि इदानीं ज्ञातं वर्तते शास्त्राणाम् अध्ययनानन्तरं किं फलम् अस्माकम् इति चेत् द्वैतज्ञानम् इति यदि उच्यते, भोः पूर्वमेव द्वैतज्ञानं वर्तते, शास्त्रज्ञानं पुनः द्वैतज्ञानार्थं फलम् इति कथम् उच्यते? अतः अज्ञातं यद्वर्तते तत् फलम् इति वक्तव्यम्। तत्रैव शास्त्राणां तात्पर्यं भवति। अतः अत्र पूर्वमेव ज्ञातत्वात् फलमपि न एतत्। अतः अत्र अद्वैतमेव उच्यते। वैफल्यात् ज्ञातत्वाच्च द्वैतं न तद्गोचरः, किन्तु अनूद्यमानमेव तत्। तद्वाक्यम् अनूद्यमानमेव वर्तते, केवलम् अनुवादकं तद्वाक्यम् इति यदि उच्यते तर्हि चेन्मा तदेव उच्यते। पृथगात्मानं प्रेरितारं च ज्ञात्वा जुष्टां ततस्तेन अमृतत्वम् एति इत्यादिना श्वेताश्वतैः तत्र फलस्य उक्तेः। अतः एतदुच्यते इदानीं पृथगात्मानं प्रेरितारं च मत्वा इति श्वेताश्वतरोपनिषदि एव एवमुक्तम्। श्वेताश्वतरोपनिषदि किमुक्तं भवति? पृथगात्मानं प्रेरितारं शङ्कराचार्य श्वेतश्वेतार उपनिषत् स्वीकरोति? स्वीकरोति। स्वीकरोति। एवञ्च तदेव उच्यते, जीवः अस्य प्रेरकः यः ईश्वरः वर्तते, ईश्वरात् अहं पृथक् इति ईश्वरात् भेदज्ञानं प्राप्नोति। भेदज्ञानं प्राप्य भेदमेव सः पोषयति, भेदविषयकचिन्तनं करोति। अतः ईश्वर अनुग्रहेण तस्य मोक्षोऽपि भवति इति अनया श्रुत्या ज्ञानस्य फलं किम् इति उक्तं? द्वैतमेव ज्ञानस्य फलम् इति उक्तम्। अतः अस्माकं मते अद्वैतस्य फलत्वं न भवति इति वयं ब्रूमः। यत् अज्ञातम् इति उच्यते तर्हि अद्वैतम्। अतः अद्वैतमेव फलम् इति ते वदन्ति, तत् न फलं भवति, तत् फलं न भवति। कुतः? ज्ञानस्य फलं किम्? द्वैतमेव फलं भवति, वेदज्ञानमेव जायते इति श्रुतिः एव वदति। श्रुतौ एव वेदज्ञानमेव फलम् इति उक्तत्वात् वेदज्ञानं फलं न भवेत् इति वक्तुं न शक्यते भवद्भिः इति अत्र उच्यते। पृथगात्मानं प्रेरितां च मत्वा जुष्टां ततो तेन अमृतत्वम् एति इति श्वेताश्वतरैः तत्र फलस्य उक्तेः फलं भवति इति तैः एव तत्र उक्तं वर्तते। अनन्तरं विरुद्धधर्मावच्छिन्न प्रतियोगितया लोके तस्य अज्ञातत्वाच्च विरुद्धधर्मावच्छिन्न प्रतियोगिकतया लोके तस्य प्रतियोगिकतया
लोके तस्य अज्ञातत्वाच्च हम्म, हम्म। अत्र अतः एवम् उच्यते अस्माकं मते हम्म, हम्म। अतः अस्माभिः एवमुच्यते इदानीं किमुच्यते अस्माभिः इति चेत् भेदः वर्तते किल अयं भेदोऽपि अज्ञात एव वर्तते भेदोऽपि हा भेदोऽपि अज्ञात एव वर्तते कः तद् उच्यते कः भेदः नैव शास्त्रस्य तात्पर्यं कुत्र वर्तते इति चेत् अज्ञाते अर्थे एव शास्त्रस्य तात्पर्यं वर्तते इति तैः उक्तम् अतः अद्वैतं पुनः अज्ञातं वर्तते अतः तात्पर्यं वर्तते इति तैरुक्तम् अतः अस्माभिरुच्यते भेदः अपि अज्ञातो वर्तते कुतः इति चेत् जीवजीवयोर्मध्ये यः भेदः वर्तते इदानीं ज्ञातः जीवेश्वरयोर्मध्ये यः भेदः वर्तते इदानीं ज्ञातो वा नैव ज्ञातः ईश्वरः नैव दृष्टः प्रत्यक्षरूपेण न सिद्धः शास्त्रेण तस्य ज्ञानं भवेत् यदि ईश्वरस्य सम्यक् ज्ञानं भवति सः सर्वज्ञः जगज्जन्मादिकर्ता सः एव इति यदा ज्ञानं भवति तदा जीवस्य ईश्वरात् भेदज्ञानम् अस्माकं जायते एवञ्च ईश्वरप्रतियोगिकभेदः ईश्वर अनियोगिकभेदः इति द्विविधोऽपि भेदः यः वर्तते तदर्थं पुनः तदर्थं पुनः ईश्वरस्य ज्ञानम् आवश्यकं भवति प्रतियोगिकभेदः प्रतियोगिक अनियोगिकभेदः हरे नमः नैव एतत् सर्वम् अतः पूर्वमेव सर्वम् अध्येतव्यं भवति तर्कशास्त्रमतः इदानीं किमुच्यते इदानीं नैव अस्मात् पुस्तकात् इदं पुस्तकं भिन्नं ज्ञातं वा एतस्मात् पुस्तकात् एतत् पुस्तकं भिन्नं वर्तते वा न वा वर्तते भेदः कुत्र उच्यते इदानीम् एतस्मात् पुस्तकात् भेदः एतस्मिन् पुस्तके वर्तते ज्ञातं वा ज्ञातम् एवञ्च यः भेदः वर्तते तस्य भेदस्य कश्चन अनियोगी भवति कश्चन प्रतियोगी भवति अनियोगी प्रतियोगी इति कश्चन सम्बन्धविशेषः निरूपितः यथा उच्यते तद्वदेव सम्बन्धविशेषः यस्मात् यस्य भेदः उच्यते पुस्तकस्य भेदः उच्यते यस्मात् उच्यते एतस्मात् पुस्तकात् उच्यते एवञ्च एतस्मात् पुस्तकात् यस्य वस्तुनः भेदः उच्यते एतद्वस्तु प्रतियोगी भवति एतत् प्रतियोगी यस्मात् भेदः उच्यते तद्वस्तु अनियोगी भवति एवञ्च अत्र पश्यतु इदं तर्कपुस्तकम् अथवा इदं तर्कपुस्तकम् इति ज्ञायताम् ओके इदं तर्कपुस्तकम् इदानीम् एवञ्च वेदान्तपुस्तकात् तर्कपुस्तकस्य भेदः वर्तते एवञ्च भेदस्य अथवा अभावस्य अनियोगी भवति कश्चन प्रतियोगी कश्चन भवति एवञ्च
तर्कपुस्तके भेदस्य प्रतियोगी भवति तत् तर्कपुस्तकं प्रतियोगित्वम् अत्र वर्तते अथवा प्रतियोगिता अत्र वर्तते अनियोगी वेदान्तपुस्तकं भवति अनियोगिता वेदान्तपुस्तके वर्तते एवञ्च अत्र भेदः वर्तते भेदस्य प्रतियोगी भवति तर्कपुस्तकं प्रतियोगिता तर्कपुस्तके वर्तते अनियोगी भवति वेदान्तपुस्तकम् अनियोगिता वेदान्तपुस्तके वर्तते एवञ्च वेदान्तपुस्तकात् तर्कपुस्तकस्य यः भेदः वर्तते सः भेदः कीदृशः भेदः इति तर्कशास्त्रे उच्यते वेदान्तपुस्तकानियोगिकः तर्कपुस्तकप्रतियोगिकः भेदः सः इत्युच्यते पुनः एकवारं वदामि वेदान्तपुस्तकात् तर्कपुस्तकस्य भेदः वर्तते कस्मात् भेदः वर्तते वेदान्तपुस्तकात् कस्य तर्कपुस्तकस्य कः वर्तते भेदः वर्तते एवञ्च भेदस्य अनियोगी भवति वेदान्तपुस्तकं यतः एतस्मात् भेदः उक्तः अतः एतद् अनियोगी भवति लोकस् दिस् इस् अतः अनियोगी भवति अनियोगी वेदान्तपुस्तकम् अनियोगी गतः धर्मः कः अनियोगित्वं मनुष्ये मनुष्यत्वं पुस्तके पुस्तकं एवञ्च अनियोगी कः वेदान्तपुस्तकम् अनियोगिता कुत्र वर्तते वेदान्तपुस्तके वर्तते भेदः सर्वदा अनियोगितया भेदः निरूपकत्वसम्बन्धेन अन्वयः निरूपितत्वसम्बन्धेन न निरूपकत्वसम्बन्धः भेदं प्रति अनियोगिता निरूपकत्वसम्बन्धेन भेदे अन्वितो भवति प्रतियोगी भवति तर्कपुस्तकं प्रतियोगिता इत्याख्य धर्मः कुत्र वर्तते तर्कपुस्तके वर्तते एवञ्च तर्कपुस्तके प्रतियोगिता वर्तते इति संस्कृते कथम् उच्यते तर्कभाषायां तर्कपुस्तकनिष्ठा प्रतियोगिता एवञ्च तर्कपुस्तकनिष्ठप्रतियोगिता प्रतियोगितया अयं भेदः निरूपकः भवति तातायोः मध्ये निरूपितत्वसम्बन्धः तायाः अर्थात् अनियोगितायाः प्रतियोगितायाः भेदे निरूपकत्वसम्बन्धेन अन्वयः अथं वा अतः तर्कपुस्तकनिष्ठ प्रतियोगिता निरूपकः अयं भेदः वेदान्तपुस्तकनिष्ठ अनियोगितया निरूपकः अयं भेदः अनयोर्मध्ये कः सम्बन्धः तर्कपुस्तकनिष्ठ प्रतियोगिता वेदान्तपुस्तकनिष्ठ अनियोगिता तयोर्मध्ये निरूपितत्वसम्बन्धः एवञ्च एवं वक्तुं शक्यते कथं वक्तुं शक्यते वेदान्तपुस्तकनिष्ठ अनियोगिता निरूपित तर्कपुस्तकनिष्ठ प्रतियोगिता निरूपकः भेदः इति वक्तुं शक्यते तथापि वक्तुं शक्यते अथवा कथं वक्तुं शक्यते वेदान्तपुस्तकनिष्ठ अनियोगिता निरूपकः तर्कपुस्तकनिष्ठ प्रतियोगिता निरूपकः वेदान्ततर्कपुस्तकयोर्मध्ये विद्यमानः भेदः इति उच्यते ज्ञातं वा ज्ञातं तदत्र उच्यते इदानीं अतः किमुच्यते इति चेत् पृथगात्मानं प्रेरितारञ्च मत्वा
जुष्टं ततो तेन अमृतत्वमेति इत्यादिना श्वेताश्वतरैः तत्र फलस्य उक्तेः भेदः यदि ज्ञायते भेदसः यदि भेदं यदि जानाति तस्य फलं भवति इति सुस्पष्टम् उक्तम्। अतः अत्र कोऽपि फलवत्वं वर्तते वा न वा इति विचारः नास्ति। फलं भवत्येव इति अत्र उच्यते इदानीं। तदेव उच्यते। हा, तदेव उच्यते। विरुद्धधर्मावच्छिन्न प्रतियोगिकतया लोके तस्य अज्ञातत्वाच्च। विरुद्धधर्मावच्छिन्न प्रतियोगिकतया लोके भेदस्य अज्ञातत्वाच्च। अर्थात् ईश्वरः वर्तते, जीवः वर्तते। जीवे किं वर्तते? अल्पज्ञत्वं वर्तते। ईश्वरे किं वर्तते? सर्वज्ञत्वं वर्तते। एवञ्च ईश्वरः कीदृशः? सर्वज्ञः, जीवः अल्पज्ञः। एवञ्च जीवेश्वरयोर्मध्ये विद्यमानः यः भेदः वर्तते सः भेदः कदा ज्ञातो भवति? उभयोः ज्ञाने सति अस्माकं सः भेदः ज्ञातो भवति। इदानीं पुनः सर्वज्ञत्वविशिष्टस्य ईश्वरस्य अज्ञातत्वात् अज्ञातविषयकः भेदः भवति। अतः भेदस्य अज्ञातत्वमपि वर्तते इति प्रतिपाद्यते। श्रुतं वा? हा, अत्र पश्यतु। इदानीम् अत्र पश्यतु, अनयोर्मध्ये यः भेदः वर्तते एतत् ज्ञातुं शक्यते। कुतः? उभयोः प्रत्यक्षविषयत्वात्। ईश्वरः किं प्रत्यक्षविषयो वा? न। ईश्वरे किं वर्तते? सर्वज्ञत्वं वर्तते। सर्वज्ञत्वधर्मावच्छिन्नः कः? ईश्वरः। मम ज्ञानं मम वर्तते। अहं कीदृशः जीवः? अल्पज्ञत्वविशिष्टः। एवञ्च अल्पज्ञत्वविशिष्टधर्मावच्छिन्नः कः? धर्मावच्छिन्नो नाम धर्मविशिष्टः। धर्मावच्छिन्नः कः? जीवः। एवञ्च अल्पज्ञत्वरूपधर्मावच्छिन्नजीवस्य ज्ञानं मम वर्तते। परन्तु अल्पज्ञत्वविरुद्ध सर्वज्ञत्वाख्य धर्मावच्छिन्न धर्मविशिष्टः कः? ईश्वरः। हाँ, सः ज्ञातो वा? न ज्ञातः। एवञ्चेत् जीवस्य ईश्वरस्य यः भेदः वर्तते सः भेदः कीदृशः भवति इदानीम् इति चेत् जीवात् ईश्वरः भिन्नः इति यदि उच्यते तर्हि जीव अनियोगिकः ईश्वर प्रतियोगिकः भेदः भवति। प्रतियोगीभूतः ईश्वरः न ज्ञातः। अतः जीव अनियोगिकः ईश्वर प्रतियोगिकभेदः अप्रसिद्धः, न ज्ञातः। इदानीं न ज्ञातः, अत्र ज्ञायते। पश्यतु, एतत् वेदान्तपुस्तकम्, एतत् तर्कपुस्तकं। मम पुनः उभयोः प्रत्यक्षविषयत्वं वर्तते। अत्र प्रत्यक्षविषयत्वं वर्तते उभयत्रापि। अतः मया वक्तुं शक्यते वेदान्तपुस्तकनिष्ठ अनियोगिता निरूपकः तर्कपुस्तकनिष्ठ प्रतियोगिता निरूपकः भेदः मम ज्ञातः इति वक्तुं शक्यते। परन्तु अत्र जीवेश्वरयोर्भेदः, जीवः ज्ञातः भवतां, परमेश्वरः ज्ञातो वा? नैव ज्ञातः। एवञ्च परमेश्वरयोर्मध्ये यः भेदः वर्तते स च भेदः कीदृशः भेदः? जीव अनियोगिकः परमेश्वर प्रतियोगिकः भेदः, अथवा परमेश्वर अनियोगिकः जीव प्रतियोगिकः भेदः। तादृशभेदः अज्ञातः। अतः अज्ञातत्वं वर्तते। भेदस्य अज्ञातत्वं वर्तते वा न वा? वर्तते। फलत्वं वर्तते वा न वा? वर्तते इति उपनिषदेव वदति। एवञ्च भेदस्य फलवत्वमपि वर्तते भेदस्य, अनन्तरं
अज्ञातत्वमपि वर्तते। अतः दासुपर्णा इत्यादि वाक्यं ग्रहीतुं शक्यते। न तस्य अज्ञातत्वाच्च अद्वैतं तु अफलम् अस्वीकारात् अज्ञातं च शशशृङ्गवत् असत्वात्। अस्माभिः किमुच्यते? इदानीम् अत्र उच्यते भवद्भिः किमुक्तं? जीवब्रह्मणोः अद्वैतं वर्तते, अद्वैतम् इदानीं केनापि न ज्ञातम्, अतः तस्य अज्ञातत्वं वर्तते, फलमपि भवति तत् इति भवद्भिरुक्तं किल? तदबद्धं। कुतः इति चेत् तदेव उच्यते। कुतः इति चेत् अद्वैतं तु अफलम्। ज्ञातं वा? अफलम् अस्वीकारात्। अद्वैतं कुत्रापि न स्वीकृतं भोः। यदि स्वीकृतं स्यात् केनापि तर्हि फलं भवेत्। अद्वैतं केनापि न स्वीकृतम्, अतः फलमेव न। अद्वैतं केनापि न स्वीकृतम्, अतः तदेव उच्यते। किमुक्तं तत्र? अद्वैतं तु अफलं। कुतः? अस्वीकारात्। अज्ञातं च तत् न ज्ञातम् इति उक्तम्। अज्ञातं च शशशृङ्गवत् असत्वात्। शशशृङ्गः वर्तते वा? न वर्तते। तद्वदेव अद्वैतमपि शशशृङ्गवत् असत्वात् अद्वैतं ज्ञातुमेव न शक्यते। तत् कथं फलं भवितुमर्हति? अद्वैतं नैव वर्तते। अद्वैतं नैव वर्तते च, न वर्तते। इदानीम् एवम् उच्यते अत्र। इदानीं पश्यतु, पाठानन्तरं भो आचार्यपुरुष भवत्कृते आम्रफलं दास्यामि इति भवद्भिः वक्तुं शक्यते। कुतः? आम्रफलम् इति पूर्वमेव अस्माकं सिद्धं वर्तते, एकं फलं सर्वैः ज्ञातम्। अतः यदि भवद्भिः आम्रफलं दीयते इति चेत् भवतु आम्रफलम् इति मया अङ्गीकर्तुं शक्यते। कुतः? आम्रफलम् इति वस्तु वर्तते पूर्वम्, अद्वैतमिति वस्तु न वर्तते। एवञ्च तस्य फलत्वं कथं भवति? फलत्वमेव नास्ति। कस्य अद्वैतम् अभूत् इदानीं वद? परन्तु कदाचित् जनाः वदन्ति यत् अहम् अद्वैतम् अनुभूतिं प्राप्तवान् इति। प्राप्तवान्। असत्यमेव वदति। सत्यं। कुतः असत्यम् इति वक्तव्यं वा? कुतः असत्यम् इति अहं वदामि। बहु वर्तते, बहु वर्तते। यतः अद्वैतमते किं भवति? आवयोर्मध्ये भेदः वर्तते, वस्तुनोर्मध्ये भेदः वर्तते। एतद् अयं भेदः कल्पितः इति उच्यते। केन कल्पितः? अज्ञानेन कल्पितः। इदानीम् अज्ञानं वर्तते, अतः अस्माकं सर्वत्र किं भवति? किं भवति? अस्माकं सर्वत्रापि भेदः। अज्ञानेन अयं भेदः, अज्ञानेन अयं भेदः अस्माकं परिदृश्यते इति ते वदन्ति। एवञ्च इदं जगत्, इदं विश्वम् एव अज्ञानेन, इदं विश्वम् एव जगत् अज्ञानेन कल्पितं वर्तते इति ते वदन्ति। माया कल्पितम् इदं विश्वम् इति तेषां वादः। तदानीं यदि यदि वेदान्त अध्ययनानन्तरं यदि अस्माकं वेदान्तस्य अध्ययनानन्तरं यदि अस्माकं ज्ञानं भवति, चरमवृत्तिज्ञानं भवति किल,
तेन ज्ञानेन अर्थात् अद्वैतज्ञानं भवति इति उच्यते। अद्वैतज्ञानेन किं भवति? अज्ञानं विनश्यति। अज्ञानं विनश्यति। यदि अज्ञानं विनश्यति तर्हि इदं जगत् अज्ञानेन कल्पितं किल? यदि अज्ञानं विनश्यति तर्हि इदं जगत् गच्छति। सः तिष्ठति वा? तस्य यत् शरीरं वर्तते तद् अज्ञानेन कल्पितं किल? सर्वमपि अज्ञानेन कल्पितम्। अतः तस्य शरीरमपि न भवेत्। अनन्तरं कः वक्तुं शक्यते इति? कं वक्तुं शक्यते? कः कं प्रति अहम् अद्वैतज्ञानं प्राप्तवान् इति कः कं प्रति वक्तुं शक्नोति? यतः यस्य अद्वैतज्ञानं भवति तस्य अज्ञानं नष्टं भवेत्। अज्ञानेन इदं कल्पितं वर्तते। यदि तस्य अद्वैतज्ञानं स्यात् तर्हि तस्य जगत् न दृश्यते। किन्तु सः अनुभूति कृत्वा रिटर्न वापस अत्र आगच्छति नैव? आगन्तुं व्यावहारिक सत्ता सत्ते सः आगच्छति। तथा न भवति। तत्र यदा अस्माकम् इदं विश्वं दृश्यते तदा अस्माकं मध्ये अज्ञानं वर्तते इत्यर्थः। यदा अज्ञानं भवति तदानीमेव इदं विश्वं दृश्यते। यतः इदं विश्वम् अज्ञानेन कल्पितं। ज्ञानं भवति चेत् किं भवति? अज्ञानं नश्यति। अज्ञानं नष्टं चेत् सर्वोऽपि लोकः नष्टो भवति। किमपि न भवति। द्रष्टुं किमपि नास्ति एव। यतः अज्ञानेन इदानीं पश्यतु, अवदामि, अत्र रजतं नास्ति। ज्ञातं वा? यदा मम इदं रजतम् इति ज्ञानं भवति, इदानीम् अज्ञानेन इदं ज्ञानं जातं मम। यदि समीपं गच्छामि तत्र गत्वा अहं पश्यामि, इदं रजतं न, इयं शुक्तिः इति ज्ञानं मम सञ्जातम्। इदानीं पुनः रजतं दृश्यते वा मम? नैव। व्यावहारिकं प्रति आगत्य पुनः रजतं पश्यामि, भवति वा? न भवति। यदा अज्ञानेन तत् कल्पितं, यदा भवताम् इयं शुक्तिः इति यदा ज्ञानं भवति तदानीम् इदं रजतम् इति अज्ञानं नष्टं भवति। ज्ञानेन अज्ञानस्य नाशः किल? यदि अद्वैतज्ञाने सत्यपि अज्ञानं यदि तथैव तिष्ठति चेत् भवताम् अद्वैतज्ञानं नैव आगतम् इत्यर्थः। यतः अज्ञानम् इतोपि वर्तते किल? यदि नश्यति इति उच्यते तर्हि पुनः तज्ज्ञानं न भवेत्। अज्ञानं नश्यति, सत्यं, किन्तु अज्ञानस्य कार्यमेव एतत्। किन्तु कार्यमेव किन्तु तदानीं यः कोऽपि इदानीम् अहं तदानीं भवन्तम् उद्दिश्य भो विज्ञानस्वामीजी अहम् अद्वैतज्ञानं प्राप्तवान् इति वक्तुं भवतां दर्शनं कथं भवति भोः? भवान् अपि अज्ञानेन सृष्टः। यदि मम ज्ञानं भवति तर्हि अज्ञानं नश्यते। अज्ञानेन कल्पितं सर्वमपि नश्यति किल? तदेव उच्यते। अतः अयमेव प्रश्नः क्रियते शास्त्रेषु क्वचित्। तत्र किम् उच्यते? मध्वाचार्याणाम् अपरोक्षज्ञानं ब्रह्मज्ञानं वर्तते वा न वा? शङ्कराचार्याणां ब्रह्मज्ञानं वर्तते वा न वा? तदुच्यते इदानीं। यदि मध्वाचार्यस्य मते
यदि मध्वाचार्यस्य ब्रह्मज्ञानं भवति तर्हि ब्रह्मा सत्यं, ब्रह्मज्ञानं प्राप्तं तदपि सत्यम्, इदं विश्वम् एतदपि सत्यम्। अतः ब्रह्मज्ञानानन्तरमपि अपरोक्षज्ञानानन्तरमपि इदं जगत् न नश्यति अस्माकं मते। भवानपि भवति, अहमपि भवामि, सर्वे भवन्ति किल। मम अपरोक्षज्ञानं जातम्, अतः अहं भवन्तम् उद्दिश्य भो महोदय मम अपरोक्षज्ञानं जातं वर्तते, अहं किञ्चित् उपदिशामि इति उपदेष्टुम् अहं शक्नोमि। भवतः नाशः भवेत् इति नास्ति नियमः। परन्तु अद्वैते यदि शङ्कराचार्याणां यदि अद्वैतज्ञानं भवति, अपरोक्षज्ञानम् अद्वैतज्ञानं ब्रह्मज्ञानं यदि भवति तर्हि तेषाम् अज्ञानं नष्टं वा न वा? नष्टं। यदि अज्ञानेन कल्पितं किल जगत्, एवञ्च यदि अज्ञानमेव नष्टं भवति, अज्ञानेन कल्पितम् इदं जगत् नष्टं भवति। जगतेव न दृश्यते, तस्य देहोऽपि न भवेत्, यतः अयं देहः अज्ञानेन कल्पितः, पञ्चभूतैः निर्मितः अयं देहः। एवञ्च अर्थात् यदा अद्वैतमते यदा ब्रह्मज्ञानं भवति इति उच्यते तदानीं झटिति सः मरणं गच्छति, सः न भवत्येव अस्मिन् लोके, तस्य किमपि दर्शनं न भवेत्, यतः सर्वम् अज्ञानकल्पितम्। अतः अतः तेषाम् एवं वादः वर्तते। किन्तु अहम् अज्ञानी अस्मि, भवान् ज्ञानी अस्ति। अहम् अपरोक्षज्ञानं, मम समीपे अपरोक्षज्ञानम् अस्ति, भवतः समीपे अपरोक्षज्ञानम् अस्ति। मया अहं दृश्यते, मया दृश्यते सर्वं, भवान् अपि सर्वं दृश्यते। अस्माकं दृष्टिभेदः किम्? नैव, तथा नास्ति अद्वैतमते। इदानीं मम द्वैतमत अहम् अपरोक्षज्ञानी, अहम् यस् न अपरोक्षज्ञानी, अहं मया दृश्यते, विश्वं दृश्यते, भवान् अपि विश्वं, अहमपि विश्वं पश्यामि। अस्माकं दृश्य एवम् अस्माकं मध्ये तदेव उच्यते, मम व्यवहारः अन्यः भवति, भवतां व्यवहारः अन्यः भवति। अहं केवलं भगवन्तम् अहं दृष्टवान्, अहम् अपरोक्षज्ञानी, मम प्रारब्धकर्म न नष्टम्, अतः अहं सर्वान् प्रति उपदिशामि अथवा ध्यानमग्नो भवामि। बदरीक्षेत्रं प्रति गत्वा अन्यत्र गत्वा वा अहं ध्यानमग्नो भवामि। सर्वे उपदेष्टारः इति न नियमः। यदि अहम् उपदिशामि, कर्म करोमि प्रतिदिनं, तस्य लेपः न भवति मम। भवद्भिः इदं जगत् दृश्यते, मयापि दृश्यते, परन्तु मम लेपः न भवति, भवतां लेपः भवति। भवद्भिः यत् कर्म क्रियते तस्य फलं भवति, मम तु यत् कर्म क्रियते तस्य कर्मणः फलं नास्ति। अतः अस्माकं मते यदि मध्वाचार्यस्य अपरोक्षज्ञानं वर्तते तर्हि सः किं करोति, सः शिष्यान् उद्दिश्य पाठं पाठयितुं शक्नोति, सर्वे द्रष्टुं शक्यते तस्य। अद्वैतमते किं भवति, एतत् सर्वम् अज्ञानकल्पितम्, तद् अज्ञानमेव यदि विनश्यति तर्हि अज्ञानकल्पितं जगत् नश्यति, तर्हि कुत्र शिष्याः भवन्ति तदानीम् इति अस्माकं मते
नैव तत्र तेषां वादः कः अहं वदामि। अद्वैतशास्त्रं 10 वर्षपर्यन्तम् अहं पाठितवान्। अतः तेषाम् अयं वादः वर्तते। किमिति चेत् अहं वदामि। इदानीम् अत्र सर्पः वर्तते। अत्र सर्पः वर्तते। सर्पम् अहं दृष्टवान्। सर्पम् अतीव भयङ्करसर्पः। तद्दृष्ट्वा किं जातं मम देहे पूर्णरूपेण कम्पनं सञ्जातम्। अतीव भीतः अहम्। अत्रैव वर्तते समीपे, तत्र गन्तुम् असमर्थः। एवं वर्तते। एवं किल? हा, एतदभूत् एकदा भवतु। अनन्तरं किं जातं भवद्भिः पाठनकाले यदा अहम् आगच्छामि तत्र नैव मिथ्याभूतं सर्पाकारं रज्जुं तत्र स्थापितवान्। अहं शीघ्रेण आगतवान्, तद्दृष्टवान्। ओहो, तादृश एव भयङ्करसर्पः अत्र वर्तते इति ज्ञानं जातं। ज्ञातं वा? ज्ञातं। तदानीं किं सम्पन्नं? कम्पनादिकं, भीतिः सर्वं सम्पन्नम्। अनन्तरं भवान् वदति, कुतो वा भीतिः महाराजा? अत्र सर्प एव नास्ति, पश्यतु एतत् रब्बर् सर्पः, पश्यतु इति भवद्भिः हस्ते गृहीत्वा मां प्रति अत्र आगत्य स्पर्शनं करोतु, किमपि न करोति इति भवान् वदति। अहम् एवं स्वीकृतवान्, एवं कृतवान्, आहा अयं न सर्पः इति ज्ञानं मम जातं वा? एवञ्च पूर्वं यत् सर्पज्ञानमासीत् तेन ज्ञानेन यत् कम्पनादिकं मयि जातम्, इदानीं तादृश सर्पभ्रान्तिः इदानीं निवृत्ता किल? समीचीनं ज्ञानं सञ्जातं किल? अयं सर्पो न इति समीचीनं ज्ञानमपि सञ्जातं। परन्तु अनन्तरं किं जातम्? अनन्तरं पाठं वदतु इति भवान् उक्तवान्। अहं कुर्वन्नेव आसम्। तदानीं भवद्भिरुच्यते, कुतो वा भीतिः? अयं न सर्पः इति ज्ञानं ज्ञातं वा न वा इति मम ज्ञानं जातं। पुनः कम्पनं कुतः? भ्रान्तिज्ञानं निवृत्तं, सत्यज्ञानं समागतम्। एवञ्च भ्रान्तिज्ञाननिवृत्त्यनन्तरमपि मद्देहे कम्पनादिकं वर्तते। झटिति न गच्छति वा? न गच्छति। पुनः यः कोऽपि एवं स्पर्शं करोति, इति पुनः भीतिं प्रदर्शयति सः। तदुच्यते तैः। तत् किम् उच्यते तैः? यदा अद्वैतज्ञानं जातं तदानीम् अज्ञानं नष्टमेव। अज्ञाने नाशितेपि अज्ञानस्य कार्यं यद्वर्तते, सर्पभीतेः यत् कार्यं मयि कम्पनादिकं वर्तते, यथा तदवशिष्यते तद्वदेव अज्ञानकार्यभूतं यत् योऽयं प्रपञ्चः वर्तते तद्वर्तते एव तस्य। तद्द्रष्टुं सः शक्नोति इति वर्णयन्ति। नैव, यदि कारणं नास्ति, कार्यं कुतः अस्ति? तदेव अज्ञानं यदा न भवति, नैव अत्र लोके दृष्टं किल इति वदन्ति। अतः तस्य उत्तरं किं? टिप्पण्यादिषु तस्य उत्तरमपि दत्तम्। उत्तरं किं नाम? तदुच्यते, दृष्टान्तः अन्यः, वस्तुस्थितिः अन्या। दृष्टान्ते अत्र सर्पः नास्ति, सर्पस्य मिथ्याज्ञानं सञ्जातं, भीतिः सञ्जाता, कम्पनादिकं सञ्जातम्। अनन्तरं
भ्रान्तिज्ञानमिति ज्ञानं जातम् अत्र सर्पो न वर्तते इति ज्ञानं जातं तदानीमपि मत् शरीरे कम्पादिकं वर्तते यथा अज्ञाने सति यथा कम्पनादिकं समुत्पन्नं तद्वदेव अज्ञानस्य अपगमनानन्तरमपि कम्पनादिकं मद्देहे वर्तते तत्र किं कारणं नाम तत्र किं कारणं नाम अयन्तु पाञ्चभौतिकः देहः देहे पूर्वं तत्र नाडीषु मध्ये या क्रिया समुत्पन्ना कंपनकारणीभूता या क्रिया समुत्पन्ना सा क्रिया झटिति न नश्यति झटिति शीघ्रमेव अनुक्षणमेव यदा नायं सर्पः पश्यतु दृष्ट्वा एवं करण अनन्तरमपि आन्तरिकदृष्ट्या या क्रिया पूर्वं सञ्जाता वर्तते सा क्रिया ज्ञानं नष्टं परन्तु क्रिया पुनः नाडीषु मध्ये या क्रिया समुत्पन्ना सा क्रिया न नश्यति अतः देहे कंपनादिकं भवति परन्तु अत्र पुनः यदि भवतां सम्यग् रूपेण अद्वैतज्ञानं भवति तर्हि पूर्णरूपेण अज्ञानं नष्टं स्यात् एवं तदा नास्ति तत्र अतः तत्र यदि अज्ञानं पूर्णरूपेण नश्यति तर्हि प्रपञ्चः न दृश्येत किञ्चित् किञ्चित् प्रपञ्चः दृश्यते इति न वक्तव्यम् दृष्टान्तस्य दार्ष्टान्तिकस्य च वैषम्यं वर्तते अत्र देहे एवं भवितुम् अर्हति सर्वत्र भवितुम् अर्हति इति नास्ति नियमः इदानीं स्प्रिङ्ग् वर्तते एवं ताडयामि फर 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 इति ताडनादनन्तरमपि एवम् एव तत्र कम्पनादिकं भवति अत्र वर्तते ताडनं कृतं कम्पनं जातम् अनन्तरम् इदानीं ताडनं कृतं वा न कृतं न कम्पनादिकं वर्तते वा नास्ति एवञ्च एकत्र एवं भवति चेत् सर्वत्र एवमेव इति न वक्तव्यम् अतः शरीरे पुनः यः कम्पः जातः तादृशकम्पं प्रति कारणं नाडीषु मध्ये योऽयं विकारः सञ्जातः सः विकारः समीचीने ज्ञाने सत्यपि झटिति सः विकारः न नश्यति अत एव तत्र प्रवर्तते परन्तु शास्त्रज्ञानं यदा ऐक्यज्ञानं जायते तदानीं पुनः झटित्येव पूर्णरूपेण अज्ञानं नष्टं भवेत् यदि न नश्यति अज्ञानं यदि पूर्णरूपेण अज्ञानं नष्टं न स्यात् तर्हि तव समीचीनज्ञानं नास्ति इत्यर्थः यदि समीचीनज्ञानं वर्तते तर्हि पूर्णरूपेण अज्ञानं नष्टं स्यात् एवं चेत् अज्ञानस्य यत् कार्यं वर्तते तत् कार्यमपि पूर्णरूपेण नष्टं स्यात् तत्र किञ्चिदवशिष्टम् एतद् न वक्तं यदि किञ्चिदवशिष्टं स्यात् तर्हि भवतः किञ्चिदेव ज्ञानं जातं ज्ञानं नास्ति अतः तथा वक्तुं न शक्यते इति वयं वदामः हरये नमः ओहो एतत् चार्ज् क्रियते केवलं